ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे भवामः। तद्धितप्रकरणे अपि तत्र अपत्याधिकारप्रकरणस्य अस्माभिः आरम्भः कृतः। तस्य प्रकरणस्य गतपाठः प्रथमः पाठः अस्माकं क्रमे प्रवृत्तः। तत्र प्रथमं सूत्रं तावत् स्त्रीपुंसाभ्यां नञ् भवनात् इति पठितं। तत्र धान्यानां भवने क्षेत्रे खञ् इत्यतः प्राक् विद्यमानेषु अर्थेषु स्त्रीशब्दात् पुंसशब्दात् च क्रमात् नञ अपि च स्नञ इति एतत् प्रत्ययद्वयं भवति इति अस्माभिः तत्र पठितं। परन्तु वत्यर्थे तु नञ अथवा स्नै न भवति। तत्र स्त्रीपुंवच्च इति ज्ञापकमादाय अस्माभिः विचारः कृतः। स्त्रीवत् पुंवत् इत्यादीनि रूपाणि साधितानि। ततः परं तत्र सूत्रम् आरब्धं। साक्षात् ततः अनन्तरमेव अष्टाध्याय्यां विद्यमानं सूत्रं द्विगोर्लुगनपत्ये इति आरब्धं। तत्र तस्य च अर्थः अस्माभिः दृष्टः। द्विगोः निमित्तं यः तद्धितः अजादिः अनपत्यार्थः प्राग्दीव्यतीयः तस्य लुक् स्यात् इति एतावान् अर्थः तत्र पठितः। ततश्च तत्र उदाहरणस्य सिद्धिः इदानीं कर्तव्या वर्तते। अस्य उदाहरणस्य रूपसिद्धिः इदानीम् अग्रे द्रष्टव्या वर्तते। एवञ्च एतावान् विषयः गतपाठे पठितः। इदानीम् अपत्याधिकारप्रकरणस्यास्य द्वितीयः पाठः भवति आरब्धः। आम्, द्वितीये अस्मिन् पाठे वयं तदेव नाम यत् उदाहरणं वर्तते पञ्चकपालः पुरोडाशः इति। तत्र विशेषेण पञ्चकपालः इत्यस्य रूपस्य सिद्धिः कर्तव्या वर्तते। तत्र व्याख्याक्रमम् अनुसरन्तः अग्रे गच्छामः। पञ्चकपालः इति संस्कृतं भक्षाः इति इति नाम संस्कृतं शुद्धीकृतम् अथवा परिष्कृतम् इत्यस्मिन् अर्थे भक्षाः नाम सः तत्र भक्षणार्थः यदि तस्य संस्कृतस्य पदार्थस्य शुद्धीकृतस्य अथवा परिष्कृतस्य पदार्थस्य भक्षणार्थः यदि गम्यमानः स्यात् तर्हि अण् इति प्रत्ययः भवति इति। विग्रहः मूले प्रदर्शितः एव। पञ्चसु कपालेषु संस्कृतः पुरोडाशः पञ्चकपालः इति भवति। एवं किल। तर्हि तत्र तदेव पञ्चसु कपालेषु संस्कृतः इति लौकिकविग्रहः भवति। ततश्च पञ्चन् सुप् कपालसुप् इति अलौकिकविग्रहः भवति। ततः तद्धितार्थोत्तरपदसमाहारे च इत्यनेन अत्र समासः भवति। प्रातिपदिकसंज्ञा सुब्लुक् एवं खलु। अतः पञ्चन् कपाल इति आयाति। ततः न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति पञ्चकपाल इति। ततश्च अत्र पञ्चकपालेषु संस्कृतः पुरोडाशः इति खलु। तर्हि तत्र पञ्चकपाल इत्यस्मात् सुप्
नाम सप्तमीविभक्तेः बहुवचनान्तं भवति। पञ्चकपालसुप् इति सुबन्तात् संस्कृतं भक्षाः इति सूत्रम् अग्रे यत् पठिष्यते तेन संस्कृतं भक्षाः इत्यस्मिन् अर्थे अण् इति प्रत्ययः भवति। एवं खलु? एवं तर्हि पञ्चकपाल अण् इति। तर्हि इदानीं तद्धितान्तत्वम् अस्य वर्तते इति कृत्वा प्रातिपदिकसंज्ञा सुब्लुक्। सुब्लुकः परं मध्ये यः सुप् आयातः तस्य श्रवणं न भवति, तस्य लुक् भवति इति। पञ्चकपाल इति अवशिष्यते। तदेव उक्तवान् संस्कृतं भक्षाः इत्यण् तद्धितार्थे द्विगुः अणो लुक् नाम अणः लुक् भवति केन द्विगोर्लुगनपत्ये इति यत् सूत्रम् अस्माभिः पठ्यमानं वर्तते तेन सूत्रेण अत्र अण् यः वर्तते सः लुकं प्राप्नोति। समीचीनं। तत्र नाम अग्रे कथयन्नस्ति व्याख्याता प्रत्ययलक्षणाभावान्नादिवृद्धिः इति। प्रत्ययलोपे प्रत्ययलक्षणम् अण् इति लुमता लुप्तः। एवं खलु? न लुमताङ्गस्य इति लुमता तस्य लोपः जातः वर्तते। अतः प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रकृतेन भवति न लुमताङ्गस्य इति निषेधात्। यदि अत्रापि प्रत्ययलक्षणं स्यात् तर्हि आदिवृद्धिः स्यात् केन तद्धितेषु चामादेः इत्यनेन, परन्तु साधु न भवति इति। एवं खलु? अतः प्रकृते पञ्चकपाल इति रूपं सिद्ध्यति। ततः सुप्रत्ययः सस्यवृत्तविसर्गे सति पञ्चकपालः इति रूपम् अस्माकं सविधे भवति लब्धम्। समीचीनम्। अत्र पञ्चकपाल इत्यस्मात् अण् इति प्रत्ययः कृतः खलु? कस्मिन् अर्थे? संस्कृतं भक्षाः इत्यस्मिन् अर्थे। तत्र पश्यन्तु किं सूत्रार्थः तत्र सङ्गच्छते वा? द्विगोः निमित्तं यः तद्धितः। किं पञ्चकपालः इत्यत्र द्विगुसमासः अस्ति वा? अस्ति एव। तद्धितार्थोत्तरपदसमाहारे च इत्यनेन द्विगुसमासः कृतः एव। ततः तन्निमित्तं यः तद्धितः। एवं किल? अत्र तद्धितप्रत्ययः द्विगोः निमित्तं तद्धितप्रत्ययः कः? अण् इति प्रत्ययः यः संस्कृतं भक्षाः इत्यनेन अस्माभिः विहितः। अजादिः, सः अजादिः अस्ति वा? सत्यम्, अजादिरपि अस्ति। पुनः अनपत्यार्थः नाम सः अपत्यार्थो अस्ति वा इति नास्ति। अपत्यार्थः नास्ति, अनपत्यार्थः एव अस्ति। यतः सः तस्यापत्यम् इत्यस्मिन् अर्थे न, परन्तु संस्कृतं भक्षाः इत्यस्मिन् अर्थे विहितः। अतः अनपत्यार्थत्वमपि तस्य वर्तते एव। प्राग्दीव्यतीयः इति। अपि च तेन दीव्यति खन्ति चेति चितम् इत्यतः पूर्वं सः पठितः। कः? संस्कृतं भक्षाः इत्यनेन विधीयते यः अण् इति। चतुर्थाध्यायस्य द्वितीयपादस्य 95तमं सूत्रं भवति। तत्तु प्राग्दीव्यतीयोण् इत्यतः पूर्वमेव अन्तर्भवति। तस्य लुक् स्यात्। अतः सूत्रस्य कृते यद्यदपेक्षितं कस्य कृते द्विगोर्लुगनपत्ये तत्तत् सर्वमपि अस्माभिः प्राप्तम्। अतः तस्य लुक् विहितः। पञ्चकपालः इत्येव रूपं स्यात्। यदि अत्र लुक् न स्यात् तर्हि तु पाञ्चकपालः इति अनिष्टः प्रयोगः स्यात्। कः अयं पञ्चकपालः? पुरोडाशः। पुरोडाशः इत्यस्य विशेषणं तद्भवति। पञ्चसु कपालेषु संस्कृतः नाम तदेव पञ्चकपालानि। कपालानि नाम तदेव पात्र विशेषाः भवन्ति। मृत्तिकया पञ्च नाम तत्र पात्रविशेषः निर्मीयते। तादृशानि पञ्चपात्राणि तेषु कपालेषु नाम कपाल इति पदेन व्यवह्रियमाणानि मृत्तिकापात्राणि अथवा मृत्तिकापात्रविशेषाः तेषु संस्कृतः नाम तेषु परिष्कृतः यः पुरोडाशः सः पञ्चकपालः पुरोडाशो भवति इत्यर्थः। समीचीनम्।
ततः पञ्चकपालस्य इदं अग्रे पृच्छति द्विगोर्निमित्तम् इति किं मूले पश्यन्तु। द्विगोः निमित्तमिति कुतः उच्यते एवं किल। नाम सः अण् द्विगुसमासाय निमित्तं नाम कारणं स्यात्। द्विगुसमासश्च तद्धितार्थोत्तरपदसमाहारे च इत्यनेन एवं खलु। अतः तद्धितार्थे अत्र द्विगुः अत्र तद्धितप्रत्ययः एषः द्विगोः निमित्तं भवति, कारणं भवति इति वयं जानीमः अस्माभिः समासप्रकरणे तद्धितार्थोत्तरपदसमाहारे च इत्यत्र पौर्वशालः इति रूपं साधितमेव। तद्वत् अत्रापि तस्य सूत्रस्य प्रवृत्तिः कर्तव्या। अतः द्विगोः निमित्तम् इति कुतः उच्यते तत्र कथयति। पञ्चकपालस्य इदं खण्डं पाञ्चकपालम् इति तत्र कथयति व्याख्याता। पञ्चसु कपालेषु संस्कृतः पुरोडाशः इत्यर्थे अणिविवक्षिते द्विगुसमासे अणः लुकि निष्पन्नात् पञ्चकपालशब्दात् तस्येदम् इत्यणि आदिवृद्धौ एवं खलु। नाम पूर्वम् अस्माभिः पञ्चकपालः इति शब्दः साधितः वर्तते एवं किल। पञ्चसु कपालेषु संस्कृतः पुरोडाशः इत्यर्थे तत्र अणिविवक्षिते द्विगुसमासे, द्विगुसमासोऽपि कृतः, ततः अणः लुक् अपि कृतः। तस्मात् यः शब्दः अस्माभिः निर्मितः पुरोडाश इत्यस्य विशेषणभूतः शब्दः यः साधितः पञ्चकपाल इति, तस्मात् शब्दात् अत्र तस्येदम् इत्यनेन अण् क्रियते एवं खलु। नाम पुरोडाशस्य इदं, तत्र पुरोडाशस्य इदं किमपि खण्डादिकम् अथवा तस्य कश्चन भागविशेषः इत्यादिकं वा। अतः तस्येदमिति अणि आदिवृद्धौ पाञ्चकपालं नाम पञ्चकपाल अण् अणित्वात् आदिवृद्धिः, पाञ्चकपाल यस्येति चैत्यनेन भत्वात् पाञ्चकपाल इत्यत्र लकारोत्तरवर्तिनः अकारस्य लोपः। अतः पाञ्चकपाल पाञ्चकपाल इति अणः लुङ् न भवति। नाम अत्र विद्यमानः यः अण् तस्य तु लुक् न भवति। कुतः? अणः द्विगुनिमित्तकत्वाभावादिति भावः। नाम प्रकृते यः तस्येदम् इत्यनेन अण् विहितः तस्य अणः द्विगुसमासनिमित्तकत्वं न भवति। नाम सः अण् द्विगुसमासस्य कृते निमित्तम् अर्थात् कारणं न भवति इत्यर्थः एवं किल। पञ्चसु कपालेषु संस्कृतः पुरोडाशः इत्यत्र तु यः द्विगुः क्रियते तद्धितार्थोत्तरपदसमाहारे च इत्यनेन, तदर्थं तु तत्र संस्कृतं भक्षाः इत्यनेन कृतः अण् कारणरूपः भवत्येव, परन्तु प्रकृते न भवति। कुतः? यदा प्रकृते तस्येदम् इति तद्धितार्थे, शुद्धे तद्धितार्थे तत्र अण् प्रत्ययः विधीयते। तत्र समासविषयः नास्ति। समासविषयस्तु पुरोडाशः पञ्चकपालः इत्यस्य शब्दस्य निर्माणाय एव पूर्वमेव प्रवृत्तः। इदानीं तत्र द्विगुसमासनिष्पन्नात् शब्दात् अस्माभिः तस्येदम् इत्यनेन अण् यदा क्रियते, नाम पञ्चकपालस्य इदम् इत्यस्मिन् अर्थे यदा अण् क्रियते, तत्र तु तर्हि तस्य लुक् न भवति। कुतः? यतः सः अण् न द्विगुनिमित्तकः। अतः तत्र आदिवृद्धिः भवति पाञ्चकपालम् इति रूपं तत्र सिद्धं भवति इत्यर्थः एवं किल। ततः कथयति अन्यत् अग्रे अन्यं प्रत्युदाहरणम् उपस्थापयति मूले ग्रन्थकारः। अजादिः किं पञ्चगर्गरूप्यम् इति। नाम द्विगु समासनिमित्तं सः तद्धितः यः अत्र भवति अपेक्षितः, सः कस्य कृते अपेक्षितः? द्विगोर्लोनपत् इत्यस्य कृते अपेक्षितः यः भवति तद्धितः, सः तत्र
अजादिः एव अपेक्षितः, यतः अण् इति अजादिः वर्तते। अजादिः यदि नास्ति तर्हि द्विगुसमासनिमित्तस्यापि तस्य तत्र लुक् न भवति। तादृशम् उदाहरणं दर्शयन्नस्ति पञ्चगर्गरूप्यम् इति। तत्र विग्रहः कथं पञ्चभ्यः गर्गेभ्यः आगतम् इति इत्यस्मिन् अर्थे हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः इत्यनेन सूत्रेण रूप्यप्रत्ययः तत्र विवक्षितः भवति। एवं किल? स च रूप्यप्रत्ययः यः वर्तते सः न अजादिः, सः तु हलादिः वर्तते, तत्र रेफः आदौ वर्तते। एवं खलु? अतः तत्र तदेव पञ्चभ्यः गर्गेभ्यः आगतम् इति विग्रहः भवति। तत्र तद्धितार्थोत्तरपदसमाहारे च इत्यनेन तत्र द्विगुसमासः क्रियते। तस्य द्विगुसमासस्य कृते अयं तद्धितार्थे द्विगौ तत्र अयं रूप्यप्रत्ययः निमित्तभूतः भवति। एवं किल? तदेव अग्रे कथयति तद्धितार्थोत्तरपदसमाहारे च इति द्विगुसमासनिमित्तत्वे अपि अजादित्वाभावात् न लुगिति भावः। नाम अजादित्वं नास्ति तस्य, कस्य? तद्धितप्रत्ययस्य। स च कः? रूप्येति प्रत्ययः। एवं किल? यदि तत्र अजादित्वमिति अर्थः कुतः लब्धः? नाम उत्तरसूत्रं यद् वर्तते गोत्रे लुगचि, ततः तत्र अचि इत्यस्य अपकर्षणं कृतं। नाम अग्रे विद्यमानस्य सूत्रस्यापि गतसूत्रं प्रति अस्माभिः स्वीकारः कृतः, तच्च अपकर्षणम् उच्यते इति गतपाठे अस्माभिः उक्तमेव। अतः प्रकृते तत्र अचि इति यत् पदं वर्तते तस्य अपकर्षणेन अयं यः अर्थः लब्धः, तेन अत्र द्विगुसमासनिमित्तप्रत्ययः यः सः अजादिः एव अपेक्षितः, हलादिस्तु नापेक्षितः। अतः प्रकृते रूप्येति हलादिः वर्तते, अतः तस्य लुक् न भवति। यदि तु अजादिः इत्यस्य तत्र अपकर्षणं विधाय अजादिः एव तत्र द्विगुसमासनिमित्तः प्रत्ययः निमित्तरूपः प्रत्ययः अपेक्षितः इति यदि न उच्येत तर्हि प्रकृते हलादि प्रत्ययः यः वर्तते रूप्यः तस्यापि लोपः स्यात्। अतः तत्र नाम तत्र तस्य लोपे सति पञ्चगर्गः इत्येव प्रयोगः स्यात्। यथा पञ्चकपालः इति साधितं तद्वत् पञ्चगर्गः इति प्रयोगः स्यात्। स तु प्रयोगः अनिष्टः। पञ्चगर्गरूप्यम् इत्येव प्रयोगः अपेक्षितः। पञ्चगर्गम् इति स्यात्, परन्तु प्रयोगः कः अपेक्षितः? पञ्चगर्गरूप्यम् इति। अत्र च रूप्यप्रत्ययः कस्मिन् अर्थे विहितः तदपि भवन्तः जानन्ति एव। पञ्चभ्यः गर्गेभ्यः आगतः, नाम ततः आगतः इत्यस्मिन् अर्थे अत्र रूप्यप्रत्ययः विधीयते, यस्य च विषये अस्माभिः विस्तरेण अग्रे पठिष्यते। समीचीनम्। इति द्वितीयं प्रत्युदाहरणम्। इदानीं तृतीयं प्रत्युदाहरणं कथयति। अनपत्ये किं? सूत्रे किम् उक्तम्? अनपत्ये नाम सः अजादिप्रत्ययः प्राग्दिव्यतीयः तद्धितनिमित्तभूतः सः अपत्यार्थकः न स्यात्। यतः प्राग्दिव्यतीयेषु अजादिषु बहवः प्रत्ययाः तत्र अपत्यार्थकाः अपि वर्तन्ते एव किल? अण् इति तु अस्माभिः प्रसिद्धः पठितः एव। अतः सः नापेक्षितः, अनपत्यार्थः एव अपेक्षितः। यदि तु सूत्रे अनपत्ये इति ग्रहणं न क्रियेत, द्विगोः लुक् इत्येव उच्येत, तर्हि अपत्यार्थस्यापि तत्र लुक् स्यात्, यस्तु नापेक्षितः। अतः तत्र कथयति, किं कथयति? अनपत्ये किं द्वयोर्मित्रयोः अपत्यं द्वयिमित्रिः इति।
तर्हि तत्र द्वयोः मित्रयोः अपत्यम् एवं किल इति तत्र लौकिकविग्रहः क्रियते। तत्र च द्वि ओस् मित्र ओस् द्वयोः मित्रयोः इति खलु विग्रहः कृतः। द्वि ओस् मित्र ओस् इत्यत्र तद्धितार्थे विवक्षिते, तद्धितार्थोत्तरपदसमाहारे च इत्यनेन द्विगुसमासः प्रातिपदिकसंज्ञा सुलुक् द्विमित्र इति अवशिष्यते। समीचीनं। तत्र कथयति अत्र अत इञ इति इञः अपत्यार्थकत्वान् लुगिति भावः। अत्र अत इञ इत्यनेन अपत्यार्थकः कः? इञ इति प्रत्ययः क्रियते। द्विमित्र इञ इञ इति ङित् वर्तते। अतः तद्धितेषु चामादेः इत्यनेन सूत्रेण आदिवृद्धिः भवति। द्विमित्र इत्यत्र द्विशब्दे यः इकारः अस्ति तस्य इकारस्य स्थाने ऐ इति वृद्धिवर्णः आयाति। अतः द्वयि मित्र इ भत्वात् मित्र इत्यत्र यः अकारः तस्य लोपः भवति। द्वयि मित्र इ मेलनेन द्वैमित्री सुप्रत्ययः सस्य रूपे विसर्गे सति द्वैमित्रिः इति रूपं सिद्ध्यति इत्यर्थः। एवं किल। ततः अत्र तदेव प्रत्युदाहरणं कुतः आरब्धं नाम तदेव अनपत्ये इति यदि नोच्येत तर्हि अत्रापि इञः लोपः स्यात्। तर्हि इञः लोपः यदि स्यात्, इञः लुक् यदि स्यात् तर्हि प्रयोगः कः स्यात्? नाम आदिवृद्धिः न स्यात्, द्विमित्रः इत्येव प्रयोगः स्यात्। अतः तत्र द्वयोः मित्रयोः अपत्यं पुमान् द्वैमित्रिः इति न सिद्ध्येत, द्विमित्रः इति अनिष्टः प्रयोगः स्यात्। अतः अपत्यार्थकस्य तु इञः इञ इत्यादिकस्य प्रत्ययस्य तु लुक् न स्यात्। तदर्थं सूत्रे किमुक्तम्? अनपत्ये इति। समीचीनम्। अग्रे किञ्चन तत्र विचारान्तरं कथ्यमानं वर्तते, तत् पश्यन्तु। न च तिस्रः विद्याः अधीयानः त्रयीविद्यः इत्यत्रापि अणो लुक् स्यात् इति वाच्यम्। तिस्रः विद्याः अधीयानः इति वर्तते। यः तिस्रः विद्याः अधीयानः वर्तते तत्र किं रूपं भवति? त्रैविद्यः त्रैविद्यः इति प्रयोगः भवति। तर्हि तत्र कथयति इत्यत्रापि अणः लुक् स्यात् इति वाच्यं। नाम अत्रापि अणः लुक् भवति इति न वक्तव्यं। कुतः? त्र्यवयवाः विद्याः त्रिविद्याः। समीचीनं। तत्र शाकपार्थिवादिः नाम शाकपार्थिवादिनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति। शाकपार्थिवादिनां शाकपार्थिवादित्वात् अत्र तत्र उत्तरपदलोपी समासः अवगन्तव्यः इति। त्र्यवयवा विद्या त्रिविद्या इति। त्रिविद्याम् अधीते त्रैविद्यः इति विग्रहे त्रिविद्यात् शब्दात् अणः द्विगुनिमित्तत्वाभावात् इति ज्ञायते वा? अत्र अणकेन तदधीते तद्वेद इति अग्रे एकं सूत्रं पठिष्यते। तर्हि तत्रापि अण इति अस्ति एव, अनपत्यार्थकः वर्तते, अजादिः च वर्तते, प्राग्दीव्यतीयश्च वर्तते, एवं किल। अतः तत्र केनापि एवं शङ्का क्रियते। नाम तिस्रः विद्याः अधीयानः अथवा अधीते अधीयानः समानः एव विषयः। त्रैविद्यः इति रूपं भवति। समीचीनं। यतः तत्र तदधीते तद्वेद इत्यनेन अणप्रत्ययः करिष्यते। यतः वैयाकरणः इत्यत्र अस्ति खलु, व्याकरणम् अधीते वेत्ति वा वैयाकरणः, तत्र तदधीते तद्वेद इत्यनेन अणप्रत्ययः क्रियते। तद्वद् अत्रापि। तर्हि प्रकृतेऽपि लुक् स्यात्। कुतः? यतः
प्रकृतेपि द्विगुसमासः वर्तते। तत्र निमित्तम् अण् इति तद्धितप्रत्ययः वर्तते। अतः तस्य लोपानन्तरम् अत्र त्रैविध्यः इति प्रयोगः न स्यात्, परन्तु त्रिविध्यः इति प्रयोगः स्यात् इति चेत् न तथा। त्रैविध्यः इत्यपि रूपं तत्र भवितुम् अर्हति, क्लेशो नास्ति। कुतः? तत्र अस्माभिः द्विगुसमासः एव नाश्रीयते। तद्धितार्थोत्तरपदसमाहारे च इत्यनेन द्विगुसमासः एव नाश्रीयते। अस्माभिस्तु अत्र शाकपार्थिवादित्वात् उत्तरपदलोपी समासः आश्रीयते। अर्थात् त्र्यवयवाः विद्या त्रिविद्या इत्येवम् उत्तरपदलोपी समासः तत्र अस्माभिः आश्रीयते। एवं खलु? तथा चेत् अत्र अण् इति अत्र द्विगुसमासः एव नास्ति। तर्हि अण् इति द्विगुसमासार्थं निमित्तभूतः अपेक्षितः, द्विगुसमासार्थः निमित्तभूतः अपेक्षितः इत्यपि अपेक्षा नास्ति खलु? अतः सापि अपेक्षा यदि नास्ति तर्हि प्रकृते अणः लुकपि न भवति। एवं खलु? यतः तत्र किमुक्तं? द्विगोः निमित्तं यः तद्धितः इति उक्तम्। अत्र द्विगुसमासः एव नास्ति, तर्हि तस्य कृते निमित्तभूतः अण् इति प्रत्ययः अपि तस्य निमित्तत्वेन गृहीतः न भवति। अत्र तु अस्माभिः शाकपार्थिवादित्वात् उत्तरपदलोपतत्पुरुषः आश्रितः। एवं खलु? शाकपार्थिवादीनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति च वार्तिकम् अस्माभिः तत्र समासप्रकरणविस्तरेण विचारितमेव वर्तते। एवं किल? अतः शाकपार्थिवादित्वात् त्र्यवयवा विद्या त्रिविद्या, तत्र अवयवा इति उत्तरपदस्य लोपं विधाय त्रिविद्या इति शब्दमादौ निर्मामः। ततः त्रिविद्याम् अधीते इत्यस्मिन् अर्थे अण् प्रत्ययः अस्माभिः क्रियते। तदधीते तद्वेद इत्यस्मिन् अर्थे। अतः त्रिविद्याम् अधीते त्रैविद्यः इति विग्रहे त्रिविद्याशब्दात् अणः द्विगुनिमित्तत्वाभावात्, नाम अत्र अयम् अण् द्विगुनिमित्तः एव नास्ति, अतः तस्य लोपोऽपि न भवति। अतः अत्र द्विविद्या आदिवृद्धिः द्वैविद्या यस्य चेत्यनेन आकारलोपः द्वैविद्य सुसस्य ऋत्वविसर्गे सति द्वैविद्यः इति तत्र प्रयोगः सिद्धः भवति। एवं किल? इदानीं मूले अनुक्तमपि अन्यत् प्रत्युदाहरणमेकम् इतोपि प्रस्तौति व्याख्याता। समीचीनं। किं कथयति? प्राग्दीव्यतीयस्य इति किम्? एवं खलु? तत्र प्राग्दीव्यतोण् इत्यस्मात् प्राग्दीव्यतः इत्यपि अनुवृत्तम् इति अस्माभिः गतपाठे श्रुतं किल? अतः तद् यदि नोच्येत तर्हि किं स्यात्? तदग्रे कथयन्नस्ति। पञ्चेभ्यः कपालेभ्यः हितं पञ्चकपालीयम् इति। अत्र तस्मै हितम् इत्यस्मिन् अर्थे छप् प्रत्ययः भवति। तेन छप् प्रत्ययः विधीयते। एवं खलु? अत्र द्विगुसमासः अपि अस्ति। तद्धितार्थोत्तरपदसमाहारे च छप् प्रत्ययः द्विगुनिमित्तोऽपि वर्तते। तस्य स्थाने इ आदेशः भवति। तदनन्तरं सः अजादिः अपि लभ्यते, सर्वं लभ्यते। परन्तु एका एव न्यूनता अस्ति। का? अयं छप् प्रत्ययः यः तस्मै हितमित्यनेन विहितः सः प्राग्दीव्यतीयः नास्ति। नाम तेन दीव्यति खनति जयति जितमिति सूत्रात् पूर्वं नास्ति। तेन दीव्यति खनति जयति जितमिति सूत्रं को वर्तते? चतुर्थाध्यायस्य चतुर्थपादस्य द्वितीयं सूत्रं तद् वर्तते। एवं खलु? तस्मै हितम् इत्यनेन छप् प्रत्ययः यः क्रियते सः क्व वर्तते, अथवा तत्सूत्रं क्व वर्तते? तत्सूत्रं तु पञ्चमाध्यायस्य प्रथमपादस्य पञ्चमं सूत्रं वर्तते। अतः प्राग्दीव्यतीयेषु अयं छप् प्रत्ययः नान्तर्भवति इति कृत्वा प्रकृते छ इति प्रत्ययस्य द्विगोर्लुगुणपत्ये इत्यनेन लोपः भवितुं नार्हति। कुतः? तत्र प्राग्दीव्यतः इति अनुवृत्तेः, नाम तस्य अनुवर्तनं द्विगोर्लुगुणपत्ये इत्यत्र वर्तते इति कृत्वा। समीचीनम्। इति प्रत्युदाहरणान्तरं स्पष्टतायै इतोपि अधिकस्पष्टतायै अत्र व्याख्यात्रा प्रदत्तम्।
समीचीनम्। तर्हि किमर्थमिदं सूत्रमत्र अपत्यादिहकारप्रकरणे इति अपि अन्ते चिन्तनीयं। सर्वं पठित्वा अस्मिन् प्रकरणे प्रयोजनं किं? प्रयोजनम् एकं तु नाम तदेव तद्धितस्य कस्यचित् द्विगुनिमित्तभूतस्य प्रत्ययस्य यदि भवन्तः लोपं कुर्वन्तः सन्ति तत्रापि कीदृशस्य प्राग्दिव्यतीयस्य अजादेश्च तद्धितेः, तर्हि अपत्यार्थकस्य तद्धितस्य लोपं यथा न कुर्युः। अपत्यार्थकः प्रत्ययस्तु रक्षणीयः, अतः एव तत्र अनपत्ये इत्युक्तम्। अतः अत्र अपत्यार्थसम्बन्धः तु अस्ति एव, सः रक्षणीयः, तस्य लोपः न भवतु इति एतदर्थं। किञ्च अष्टाध्याय्यामपि साक्षात् स्त्रीपुंसाभ्यां नञ्स्नयो भवनात् इत्यतः अग्रिमं सूत्रं द्विगोर्लुवनपत्ये इति भवत्येव। समीचीनम् इति तत्र अस्य प्रयोजनं भवति इति। एतावान् च विशेषः अस्मिन् सूत्रे वर्तते द्विगोर्लुवनपत्ये इत्यत्र। अधुना तत्र अग्रिमं यद्वर्तते सूत्रं तत्सूत्रम् अस्माभिः अत्र पठिष्यते। अष्टाध्यायी क्रमानुसारं साक्षात् अग्रिमं सूत्रं भवति गोत्रे लुगचि इति। तत्र पदच्छेदः कथमिति चेत् गोत्रे इति सप्तमीविभक्तेः एकवचनं भवति, अलुकु इति प्रथमाविभक्तेः एकवचनान्तं भवति, अचि इति सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र नलुक् अलुक् इति नैतत्पुरुषसमासः अलुक् इत्यत्र। प्राग्दीव्यतोण् इत्यतः प्राग्दीव्यतः इति अनुवर्तते, ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वमपि अत्र लभ्यते। अस्तु, व्याख्यातारं पश्यामः किं कथयति। गोत्रे लुगचि अलुक् इति छेदः नाम तत्र पूर्वरूपसन्धिः वर्तते इत्यर्थः। अतः गोत्रे इति एकं पदम् अलुक् इति पृथक्तया तस्य विच्छेदः कर्तव्यः इत्यर्थः। प्राग्दीव्यतः इत्यनुवृत्तेः प्रत्ययाधिकाराच्च प्राग्दीव्यतीये प्रत्ययः इति लब्धम्। प्राग्दीव्यतः इति अनुवर्तते खलु, अपि च प्रत्ययाधिकाराच्च प्रत्ययः इत्यस्य अधिकारः वर्तते इत्यपि मया उक्तमेव पूर्वम्। अतः प्राग्दीव्यतीये प्रत्यये इति अत्र लब्धं भवति, नाम एतावान् अर्थः अत्र लब्धः भवति। अचि इति तद्विशेषणम्, अग्रे किमुक्तं तत्रैव नाम सूत्रे एव यत् अस्ति अचि इति तस्य विशेषणं वर्तते। कस्य? प्राग्दीव्यतीये प्रत्यये इति, नाम तस्य प्रत्यये इति पदस्य विशेषणं किम्? अचि इति भवति। अतः तदादिविधिः केन? यस्मिन् विधिस्तदादावल्ग्रहणे इत्यनेन कथयति विषयसप्तम्येषा न तु परसप्तमी इति। का? अचि, अपि च प्राग्दीव्यतीये प्रत्यये इति च यद् लब्धं तस्य च विशेषणं यदस्ति अचि इत्यत्र सर्वत्रापि विषयसप्तमी एव वर्तते। क्षन्तव्य विषयसप्तमी एव वर्तते, परसप्तमी नास्ति। नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति अत्र नोपतिष्ठते। किमर्थं नोपतिष्ठते इत्यत्र तत्र अग्रे अस्माभिः विस्तरेण शास्त्रार्थः कर्तव्यः वर्तते। सद्यः तु एषा विषयसप्तमी एव वर्तते, अतः एव तत्र विषयसप्तमीबलादेव सूत्रार्थे वक्ष्यते अजादौ प्राग्दीव्यतीये विवक्षिते इति, न तु अजादौ प्राग्दीव्यतीये परे इति अर्थः न वक्ष्यते।
अजादौ प्राग्दीव्यतीये विवक्षिते इत्येव तत्र अर्थः उच्यते। एवं किल। स च अर्थः तत्र सैव अर्थः तत्र अपेक्षितः वर्तते। किमर्थम् अपेक्षितः वर्तते इति सर्वमपि सूत्रं पठित्वा अग्रे स्फुटं भविष्यति। सद्यः अत्र इदमेव बुद्धौ स्थापयामः। नाम अत्र विषयसप्तमी एव वर्तते, परसप्तमी तु एषा नास्ति इत्यर्थः। एवं किल। आम्, तदाह नाम सूत्रार्थं कथयति। किं कथयति? अजादावित्यादिना गोत्रप्रत्ययस्य इति। पश्यन्तु मूले किमुक्तम्। गोत्रे इत्यपि अस्ति खलु, तदपि बुद्धौ स्थापनीयं। गोत्रे इति सूत्रे पदमस्ति खलु इत्यर्थः। अतः सूत्रार्थः अजादौ प्राग्दीव्यतीये विवक्षिते, नाम तादृशे प्रत्यये विवक्षिते यः प्रत्ययः अजादिः भवति, पुनः प्राग्दीव्यतीयः च भवति। अतः अजादौ प्राग्दीव्यतीये विवक्षिते गोत्रप्रत्ययस्य अलुक् स्यात् इति। नाम तत्र तत्र विहितः गोत्रप्रत्ययस्य यः लुक् सः न भवति, अलुक् स्यात् इति। एतेन अलुक् विधीयमानः वर्तते इति स्मर्तव्यम्। एवं किल। गतसूत्रेण द्विगोर्लुगनपत्ये तेन लुक् विहितः। प्रकृते गोत्रे लुगचि इत्यनेन सूत्रेण अलुक् विधीयमानः वर्तते इति स्मर्तव्यम्। एवं किल। अस्तु, तर्हि अग्रे कथयति व्याख्याता गोत्रप्रत्ययस्य इति। गोत्रार्थकप्रत्ययस्य इत्यर्थः। एवं खलु। अतः गोत्रार्थकः प्रत्ययः केन, तत्सर्वम् अस्माभिः अनुपदमेव ज्ञास्यते। अपि च गोत्रञ्च नाम किं तदपि अग्रे अग्रे स्पष्टीभविष्यति। अस्तु, गोत्रार्थकः प्रत्ययः कश्चन प्रत्ययाः केचन पठिताः सन्ति तद्धितप्रकरणे। तेषां गोत्रप्रत्ययार्थानाम् अथवा तस्य गोत्रार्थकप्रत्ययस्य विषये अत्र उच्यमानं वर्तते इत्यर्थः। एवं किल। अतः किमुक्तं गोत्रप्रत्ययस्य इति, नाम गोत्रार्थकप्रत्ययस्य इत्यर्थः। अग्रे कथयति लुकः प्रत्यय अदर्शनत्वात् प्रत्ययस्य इति लब्धम् इति। एवं किल। नाम लुकः प्रत्यय अदर्शनत्वात्, नाम तत्र लुकः प्रत्ययादर्शनत्वं भवति, नाम प्रत्ययस्य अदर्शनत्वं विधत्ते अथवा विदधाति कः लुक् इति। अतः प्रत्ययस्य इति लब्धम् इत्यर्थः। एवं किल। नाम गोत्र इति कश्चन प्रत्ययः अत्र वर्तते इत्यर्थः। तर्हि पूर्वं यदुक्तं प्रत्ययाधिकारात् प्रत्ययः इति लभ्यते, प्राग्दीव्यतीये प्रत्यये इति लभ्यते, तदपि अस्ति एव, परन्तु तत्र द्विः न लिखितं सूत्रे। नाम अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते गोत्रप्रत्ययस्य अलुक् स्यात्, नाम गोत्रप्रत्ययः यः वर्तते तस्य अलुक् स्यात्। द्विः तत्र प्रत्यये इति न पठितं क्व सूत्रे, परन्तु तत्र एकवारमेव प्रत्ययस्य इत्येव पठित्वा सूत्रार्थः उक्तः, नाम तथापि स्पष्टता जायते इत्यर्थः। अत एव तत्र व्याख्याता पूर्वम् उक्तवान् खलु, अत्रैव व्याख्यायां पश्यन्तु उपरि। नाम प्राग्दीव्यतः इत्यनुवृत्तेः प्रत्ययाधिकाराच्च, नाम प्रत्ययस्य अधिकारोऽपि वर्तते। प्राग्दीव्यतीये प्रत्यये इति लभ्यते। पुनः अत्र आगत्य कथयन् अस्ति किं, लुकः प्रत्यय अदर्शनत्वात्, नाम प्रत्ययस्य अदर्शनं करोति कः, लुक् इति। एवं किल। तत्र प्रत्ययस्य इति लब्धं, तर्हि अत्र यत् प्रत्ययस्य इति पदम् अत्र अनया युक्त्या लब्धं तत्तु गोत्रप्रत्ययस्य इत्यत्र श्रूयते। यच्च पूर्वं प्राग्दीव्यतीये प्रत्यये इति व्याख्यात्रा व्याख्यातं तत्प्रत्यये इति अजादौ प्रत्यये
प्राग्दीव्यतीये विवक्षिते तत्र योजनीयम् इत्यर्थः इति कथयन् अस्ति इति अभिप्रायः व्याख्यातुः। एवं खलु। तर्हि सूत्रार्थः आहत्य कथं कर्तव्यः इति चेत् अजादौ प्राग्दीव्यतीये प्रत्यये विवक्षिते गोत्रप्रत्ययस्य अलुक् स्यात्। नाम अजादिः प्राग्दिव्यतीयः कश्चन यदि प्रत्ययः वर्तते तेषु अपि यदि कश्चन गोत्रसंज्ञकः प्रत्ययः वर्तते तर्हि तस्य लुक् न भवति, तस्य अलुक् भवति इति अर्थः सूत्रस्य। तत्र अपत्यं पौत्रप्रभृतिगोत्रम् इत्यनेन इति सूत्रेण अग्रे अस्माभिः गत्वा अस्मिन्नेव प्रकरणे अचिरेण अग्रे अस्माभिः तत्र गोत्रसंज्ञाविषये अपि पठिष्यते। अस्तु, सद्यः तु अत्र गोत्रसंज्ञकः प्रत्ययः एषः भवति, एतेन विधीयते इति उक्त्वा वयम् अग्रिमाणां प्रक्रियाणां निर्वाहं कुर्मः। समीचीनम्। अग्रे कथयति गर्गाणां छात्राः मूले गर्गाणां छात्राः सन्ति, तत्र कथयति वृद्धाच्छः इति कथयति। अस्तु, प्रक्रियाक्रमम् इदानीं दर्शयति व्याख्याता। कथयति वक्ष्यमाण उदाहरणविग्रहप्रदर्शनम् इति। वक्ष्यमाणम् उदाहरणं किम् अस्माभिः साधनीयं वर्तते, लक्ष्यं किं वर्तते, गार्गीयाः इति उदाहरणम् अस्माभिः साधनीयं वर्तते, तदस्ति लक्ष्यं। समीचीनं। गार्गीयाः इति साधनीयं वर्तते, तस्य अत्र विग्रहः एवम् आरब्धः, एवं प्रदर्शितः मूले एव, केन, अस्माकं मूलकारेण। तदेव उक्तवान्। वक्ष्यमाण विग्रहप्रदर्शनम् इदम्। अग्रे कथयति गर्गस्य गोत्रापत्यं गार्ग्यः। नाम गर्गस्य गोत्रापत्यं नाम गोत्रसंज्ञकं यत् अपत्यम्, अपत्यं पौत्रप्रभृतिगोत्रम् इति अग्रे पठिष्यते। समीचीनम्। अतः नाम तत्र पौत्रप्रभृतयः ये भवन्ति, पौत्रात् आरभ्य याः सन्ततयः भवन्ति तासां गोत्रसंज्ञा इत्युच्यते, तद् अग्रे अस्माभिः पठिष्यते। समीचीनम्। अतः गर्गः यः वर्तते तस्य गोत्रापत्यं कः भवति, गार्ग्यः भवति। कथं, तत्र गर्गशब्दात् ञञ् इति प्रत्ययः साध्यते। समीचीनम्। अतः तत्र गर्ग यञ् आदिवृद्धिः केन तद्धितेषु चामादेः इत्यनेन गार्ग य, पुनः गार्ग इत्यत्र ग इत्यत्र अकारस्य लोपः, गार्ग य गार्ग्य इति। ततः सुप्रत्ययः सस्यरुत्तविसर्गे सति गार्ग्यः इति प्रयोगः भवति। समीचीनम्। ततः कथयति गर्गस्य गोत्रापत्यानि इति बहुत्वविवक्षायां यञ् कृते खलु गर्गस्य गोत्रापत्यानि इत्यस्मिन् विषये इति बहुत्वविवक्षायां, नाम बहुवचनं यदा विवक्षितं, यञ् कृते यञ् इति प्रत्ययः क्रियते। का स्थितिः आयाति तत्र, गर्ग यञ्, तस्य यञञोश्च इति एकं सूत्रम् अस्माभिः अग्रे पठिष्यते। एवं किल, यञञोश्च इति तत्सूत्रं तदेव वस्तुतः द्वितीयाध्याये तत् पठ्यते, चतुर्थे पादे। तस्य कः अर्थः इति चेत् गोत्रे यत् अयन्तं, गोत्रे यत् ययन्तं नाम ञञ् प्रत्ययः यस्य अन्ते भवति, अयन्तञ्च नाम अञ् प्रत्ययः यस्य भवति, तद् अवयवयोः एतयोः कयोः, ञञ् इत्यस्य अञ् इत्यस्य च लुक् स्यात्, नाम लुक् भवति। कदा, तत्कृते बहुत्वे, यदा बहुवचनत्वं विवक्षितं भवति इति बुद्धौ स्थापनीयम्। अत्र नाम ञञयोश्च इत्यस्य सूत्रस्य किञ्चित् अत्र अर्थः अस्माभिः स्पष्टतया बुद्धौ स्थापनीयः। नाम बहुवचने एव तत्र लोपः भवति।
समीचीनम्। अतः पश्यन्तु, पूर्वं स्पष्टतया उक्तवान् किं, गर्गस्य गोत्रापत्यं तु गार्ग्यः भवति, गर्गस्य गोत्रापत्यं पुमान् यः भवति सः गार्ग्यः भवति। गर्गादिभ्यो ञञ इत्यनेन ञञ प्रत्ययः विधीयते, गार्ग्यः इति रूपं सिद्ध्यति। द्विवचने अपि गार्ग्यौ इति रूपं स्यात्। समीचीनम्। अग्रे कथितवान् एषः गर्गस्य गोत्रापत्यानि इति बहुत्वविवक्षायां, नाम यत्र बहुवचनं विवक्षितं भवति, यञ नाम यञ प्रत्ययः क्रियते कस्मिन् अर्थे, गोत्रापत्यार्थे एव। अतः का स्थितिः जायते, गर्ग यञ इत्यवस्थायाम्, अपि च बहुवचनविवक्षा अस्ति अत्र इति स्मरन्तु। नाम बहुत्वविवक्षायां यञ कृते तस्य ञञञोश्च इति लुकि, नाम तेन लुक् भवति। अतः किं रूपं भवति, गर्गाः इति भवति इत्यर्थः। समीचीनम्। बहुवचने गर्गाः इति रूपं भवति कस्मिन् अर्थे, गोत्रापत्यार्थे इति तत्र सामान्येन गर्गशब्दस्य एका व्यवस्था अत्र उक्ता। उत्तमम्। इदानीम् अग्रे कथयति वृद्धाच्छः इति। नाम गार्ग्यशब्दात् उक्ते अर्थे छ प्रत्ययः इत्यर्थः। नाम गार्ग्यशब्दः यः अस्माभिः साधितः अधुनैव, एकवचने गार्ग्यः इति साधितः, द्विवचने गार्ग्यः इति द्विवचने गार्ग्यौ इति साधितः, बहुवचने तु गर्गाः इति भवति इति तत्र तां व्यवस्थाम् अत्र सामान्येन उक्तवान् एषः। अपि च लुक्केन तदपि अस्माभिः दृष्टं, ञञञोश्च इत्यनेन तत्र लुक् कृतः, तस्य च अर्थः अपि सामान्येन अस्माकं बुद्धौ तत्र अस्ति एव। नाम गोत्रे यत् ययन्तम् अयन्तञ्च तस्य अवयवयोः एतयोः कयोः, नाम ञञ इत्यस्य ऐ इत्यस्य च लुक् भवति कदा, तत्कृते बहुत्वे, नाम यदा बहुत्वं विवक्षितं भवति तदैव, नान्यथा इत्यपि बुद्धौ स्थापनीयं। समीचीनम्। इदानीम् अग्रे कथ्यते, मूले पश्यन्तु, वृद्धाच्छः। चतुर्थाध्यायस्य द्वितीय पादस्य 1400तमं सूत्रं भवति किं, वृद्धाच्छः इति। प्राग्दिव्यतीयः एव भवति, एवं किल। अपि च अजादिः अपि वर्तते। समीचीनम्। अतः तत्र कथयति गार्ग्यशब्दात् उक्ते अर्थे छ प्रत्ययः इत्यर्थः। समीचीनं। का स्थितिः जाता, गार्ग्य छ, छस्य इ आदेशः सूत्रमस्माभिः पठितं वर्तते। क्व, स्त्रीप्रत्ययप्रकरणे कथं वर्तते तद्, आयने यिनि यः फडखझघां प्रत्ययादीनाम्, एतेन छ इति व्यञ्जनस्य स्थाने इ आदेशः भवति। का स्थितिः जाता, गार्ग्य ईय। तस्मिन् भविष्यति अजादौ परे, नाम तस्मिन् तस्य छ प्रत्ययस्य तस्मिन् छ प्रत्यये विवक्षिते सति, तदेव अत्र सूत्रार्थः स एव ग्राह्यः। नाम एतावता वस्तुतः छ प्रत्ययः न कृतः वर्तते, परन्तु सः भविष्यति इति सूचितम् एतावता विवरणेन। परन्तु अत्र अर्थः कः ग्राह्यः, उपरि पश्यन्तु, अजादौ प्रत्यये विवक्षिते, नाम अजादिप्रत्ययः यः वर्तते तस्मिन् प्रत्यये विवक्षिते। समीचीनं। तत्र अजादौ प्रत्यये विवक्षिते ञञयोश्च इति प्राप्तः लुङ् न भवति इति, एवं किल। नाम अजादिप्रत्ययः अत्र विवक्षणीयः वर्तते अस्माभिः गार्ग्य इत्यस्मात् अपि शब्दात्, गर्गाणां छात्राः इत्यस्मिन् अर्थे इत्यर्थः। अतः तत्र छ प्रत्ययः कदा सम्भवति, यदा गार्ग्य इति शब्दः लभ्यते। गार्ग्य इति शब्दः कदा लभ्यते, यदा तत्र यञ इति प्रत्ययः भवति। कस्मात् शब्दात्, गर्ग इति शब्दात्। तत्र अवधानं कर्तव्यं, गर्ग इति शब्दात् यञ प्रत्ययसत्येव गार्ग्य इति शब्दः यः लभ्यते तस्य एव वृद्धसंज्ञा। कुतः, वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति वयं जानीमः। यस्य शब्दस्य अचां समुदाये आद्यः अच् वृद्धिसंज्ञकः भवति तस्य वृद्धसंज्ञा भवति इति वयं जानीमः, एवं खलु। अतः प्रकृते यञ यदि अस्ति तर्हि एव अस्य वृद्धसंज्ञा स्यात्। यदि वृद्धसंज्ञा स्यात् तदा एव अत्र छ प्रत्ययः स्यात्।
वृद्धाच्छः इत्यनेन, अन्यथा तेन छ प्रत्ययः न स्यात् वा न वा। अतः कथयति तदेव छ छस्य इयादेशः तस्मिन् भविष्यति अजादौ परे, नाम अजादौ प्रत्यये परतः अथवा अजादौ प्रत्यये विवक्षिते अजादित्वं कथं तस्य इयादेशानन्तरम् अजादित्वं लभ्यते एव। ञञयोश्चेति प्राप्तो लुङ् न भवति, नाम ञञयोश्च इत्यनेन तत्र अपि च बहुवचने एव अस्माभिः गार्गीयाः इति रूपं साधनीयं वर्तते। अतः ञञयोश्च इत्यनेन अस्माभिः गर्गाः इति इत्यत्र यथा लुक् कृतः तद्वत् प्रकृते अपि लुक् न भवति इत्यर्थः। लुक् न यदि भवति तर्हि ञञ् तत्र तिष्ठत्येव, ञञः कारणात् तत्र नाम तस्य आदिवृद्धिः अपि तिष्ठत्येव। अतः वृद्धसंज्ञकः गार्ग्य इति शब्दः अपि अस्माकं कृते लभ्यते एव। अतः तस्मात् छ प्रत्ययः भवितुम् अर्हत्येव इत्यर्थः। समीचीनं कथयति। तथा च अपि च अत्र वृद्धाच्छः इति यत् सूत्रं वर्तते किल, तस्य सामान्येन अर्थः तु ज्ञायते एव किल। नाम वृद्धसंज्ञकः यः वर्तते शब्दः तस्मात् छ प्रत्ययः भवति इति शैशिकेषु अर्थेषु। तत्र शैशिकाः अर्थाः अग्रे पठिष्यन्ते। नाम उक्तादन्याः अर्थाः शेषाः शिष्टाः, नाम अवशिष्टाः अर्थाः। तत्रैव गर्गाणां छात्राः इत्यस्मिन् अर्थे अस्माकं कृते प्रकृते ईय इति आदेशः, नाम छ इति प्रत्ययः अपेक्षितः वर्तते। समीचीनं। तस्मिन् प्रत्ययविवक्षिते तु अत्र नाम स च प्रत्ययः छ प्रत्ययः वृद्धाच्छः इत्यनेन कर्तव्यः। परन्तु वृद्धाच्छः इत्यनेन यदि कर्तव्यः तर्हि तस्य कृते वृद्धसंज्ञकः शब्दः अपेक्षितः। समीचीनम्। इदानीं वृद्धसंज्ञकः शब्दः यदि अपेक्षितः तर्हि तत्र गर्गशब्दात् ञञ् प्रत्ययः अपेक्षितः एव, यः गोत्रापत्यार्थे कृतः वर्तते। यदि सः ञञ् नास्ति तर्हि तु तत्र तस्य वृद्धसंज्ञा एव न स्यात्। निमित्तापाये नैमित्तिकस्याप्यपायः स्यात्। ञञ् एव लुप्तः यदि तर्हि आदिवृद्धेः प्रसङ्गः अपि न तिष्ठति। आदिवृद्धेः प्रसङ्गः यदि न तिष्ठति तर्हि गर्ग इत्येव शब्दः अस्माकं सविधे उपलब्धः भवति। गर्ग इत्येव शब्दः यदि उपलब्धः स्यात् तर्हि तस्मात् तु तदेव गर्गाणां छात्राः इत्याद्यर्थे तत्र अस्माकं सविधे तत्र नाम तत्र छ प्रत्ययः एव न भवितुम् अर्हति, यतः गर्ग इति शब्दः एव लभ्यते। अतः किमुक्तं प्राग्दिव्यतीये अजादौ विवक्षिते, नाम प्राग्दिव्यतीये अजादौ प्रत्यये विवक्षिते गोत्रप्रत्ययस्य अलुक् भवति इति, नाम गोत्रप्रत्ययस्य तत्र लुक् न भवति इति। अतः एव तत्र अजादिप्रत्ययः अत्र विवक्षितः वर्तते छ प्रत्ययः वृद्धाच्छः इत्यनेन शैशिकेषु अर्थेषु विवक्षितः वर्तते। तेषु शैशिकेषु अर्थेषु गर्गाणां छात्राः इत्यादयः अर्थाः अपि अन्तर्भवन्ति इति कृत्वा एवं किल इति कृत्वा अत्र ईयादेशः नाम छ प्रत्ययः भवत्येव इति। अतः तत्र नाम ञञः लुक् न भवति, आदिवृद्धिः तिष्ठत्येव, अतः छ प्रत्ययोऽपि भवत्येव इत्यर्थः। समीचीनं। गर्गाणाम् इति तदेव गर्गाः इति पूर्वं साधितं खलु अस्माभिः। अधुना उपरि ञञयोश्चेत्यनेन लुक् कृतः बहुवचने, तस्यैव षष्ठीविभक्तेः बहुवचनं वर्तते गर्गाणाम् इत्यर्थः। अतः तत्र षष्ठीविभक्तिः कथं स्यात्, गार्ग्यस्य गार्ग्ययोः गर्गाणाम् एवं रीत्या तत्र रूपं स्यात्। यतः बहुवचने तत्र ञञयोश्चेत्यनेन लुक् भवति इत्यर्थः। स च लुक् बहुवचने अपि तत्र अजादौ प्राग्दिव्यतीये विवक्षिते न भवति इत्याशयः। समीचीनम्। अतीव सूक्ष्मबुद्धिः अत्र कर्तव्या भवति। अतः अवधानेन तानि तानि सूत्राणि यानि सर्वाणि उक्तानि तानि अवधानेन दृष्ट्वा अस्माभिः अत्र प्रवर्तनीयं, तदा पूर्णतया विचारः स्पष्टः भवतु नाम। अस्तु, तर्हि छ प्रत्ययः विहितः। ञञः लुक् च न भवति। ञञः अलुकः कारणादेव छ प्रत्ययाय अवकाशः लब्धः, यतः तस्य कृते वृद्धसंज्ञकः शब्दः अपेक्षितः भवति। अतः अग्रे इदानीं व्याख्याता किं कथयति तत् पश्यन्तु। तथा च गार्ग्य ईय इति स्थिते का स्थितिः जाता, गार्ग्य ईय इति स्थितिः जाता। यस्येति च इति ञञः यञः
अकारस्य लोपे का स्थितिः जाता? गार्ग्य ईय, एवं खलु? वा न वा? गार्ग्य ईय इति स्थिते मूले व्याख्यायां लिखन् एव अस्ति सर्वामपि स्थितिः। गार्ग्य ईय इति स्थिते परिशिष्टस्य ञयः यकारस्य लोपमाह, नाम रूपं किं साधनीयमस्ति? गार्गीयाः इति रूपं साधनीयं वर्तते। तत्र विद्यमानः यः यकारः सः यदा लुप्तः भविष्यति ततः परमेव खलु तत्र गार्गीयाः इत्यस्य प्रयोगस्य वयं सिद्धिं कर्तुं शक्नुमः। एवं वा न वा? यदि एषः यकारः मध्ये अस्ति तर्हि तु गार्गीयाः इति अनिष्टः प्रयोगः स्यात्। प्रयोगः कः अपेक्षितः? गार्गीयाः इत्येव तत्र प्रयोगः अपेक्षितः वर्तते। अतः तस्य लोपस्य तत्र विधानार्थम् अग्रिमं सूत्रम् अत्र उच्यमानं वर्तते। तदर्थम् इदानीम् एषः तल्लोपं कर्तुं प्रविशन्नस्ति तत्र षष्ठाध्यायं। समीचीनं। षष्ठाध्यायः वर्तते, तस्य चतुर्थः पादः वर्तते। तत्रापि एकपञ्चाशदधिकं शततमं सूत्रं च तत्र भवति। किम्? आपत्यस्य च तद्धितेनाति इति। तस्य पदपरिचयं प्राप्नुमः। प्रथमं पदं वर्तते आपत्यस्य, द्वितीयं पदं वर्तते च, तृतीयं पदं वर्तते तद्धिते, चतुर्थं पदं वर्तते अनाति इति। तत्र आत् इति तप्रकरणं। समीचीनं। न आत् अनात्, तस्मिन् अनाति इति। समीचीनम्। अत्र कस्य कस्य अनुवर्तनम् इति सर्वमपि अस्माभिः अत्र इदानीं चिन्तनीयं वर्तते। व्याख्याता कथयति अनाति इति छेदः, नाम अनाति इति अत्र पदच्छेदः ज्ञातव्यः इत्यर्थः। तत्रैव अष्टाध्याय्याः क्रमे सूत्राणि एवं भवन्ति। कथं भवन्ति? ढे लोपो कद्र्वाः यस्येति च सूर्यतिष्यागस्त्यमत्स्यानां उपधायाः। एतत् सूत्रं स्त्रीप्रत्ययप्रकरणे पठितं। तदनन्तरं हलस्तद्धितस्य इत्यपि पठितं। तदनन्तरम् अस्ति किम्? आपत्यस्य च तद्धितेनाति इति। तर्हि अत्र कथयति व्याख्याता ढ्रेलोपोकद्रवाः इत्यतः लोपः इत्यनुवर्तते। समीचीनं। सूर्यतिष्यागस्त्यमत्स्यानां उपधायाः इत्यतः य इत्यनुवर्तते। समीचीनं। ततः तच्च षष्ठ्यन्तम् अनुवर्तते इति, नाम षष्ठ्यन्ततया विपरिणमय्य अत्र अनुवर्तते इत्यर्थः। नैव, तत्र षष्ठ्यन्तमेव अस्ति, विपरिणामस्य अपेक्षा नास्ति। य इति व्यञ्जनरूपस्य तत्र षष्ठीविभक्तेः एकवचने यः इति भवति इत्यर्थः। समीचीनं। हलस्तद्धितस्य इत्यतः हलः इति पञ्चम्यन्तम् अनुवर्तते। समीचीनं। तदाह, अतः सूत्रार्थम् आह। सूत्रार्थं कथमाह तत् पश्यन्तु। हलः परस्य, नाम व्यञ्जनरूपः हल् आदौ अपेक्षितः, तस्मात् परस्य, एवं किल? आपत्ययकारस्य, आपत्यस्य इत्युक्तं खलु? अपत्यस्य इदम् आपत्यं, तस्य आपत्यस्य अयमपि तद्धितप्रयोगः एव वर्तते। आपत्ययकारस्य लोपः स्यात् तद्धिते परे, नाम आपत्यस्य अकारस्य आपत्यरूपः यः यकारः अस्ति तस्य लोपः भवति कदा? तद्धिते परे, न त्वाकारे। नाम तद्धितेषु अपि तत्र आकारः आदौ न स्यात् इत्यर्थः। नाम तादृशः तद्धितप्रत्ययः परतः स्यात्, तस्य आदौ आ इति वर्णः न स्यात्। अयमर्थः कुतः लभ्यते? अनाति इत्यस्मात्। अग्रे किं कथयति व्याख्याता? अपत्यार्थकयकारस्य इत्यर्थः, नाम अपत्यार्थकः यः यकारः वर्तते तस्य इति एतावान् सूत्रार्थः वर्तते। तत्र
इतः अग्रिमं विचारं नाम गार्गीयाः इत्यस्य रूपस्य सिद्धिं तु वयम् अग्रिमे पाठे करिष्यामः। अद्य तावत् अस्य सूत्रस्य अर्थः अस्माभिः ज्ञातः, एवं किल। एवञ्च अत्रैव वयं मङ्गलं कुर्मः अद्यतनपाठस्य। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितेषु अपत्याधिकारप्रकरणस्यास्य द्वितीयः पाठः अपि सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।